श्रीरामकृष्णाय नमः। Shri Sharadambikaya Namaha, Shri Matre Namaha. We are on day 14. Today we learn names 64 to 73. If you can, sit comfortably and repeat along with me. Let us begin with a gentle prayer. Dear Devi, may your grace guide us. Help us truly understand your names and protect us from distractions along this journey. Let us begin. Devarshi Gana Sanghata Stuyamanathma Vaibhava. Devarshi Gana Sanghata Stuyamanathma Vaibhava. She who's in her divine glory is praised by assemblies of celestial sages, जो देवर्षियों के समूहों द्वारा जिनके आत्मिक वैभव की स्तुति की जाती है। देवर्षि गण संघात स्तूयमानात्मवैभवा। देवर्षि गण संघात स्तूयमानात्मवैभवा। देवर्षिगणसङ्घात स्तूयमानात्मवैभवा। भण्डासुर वधोद्युक्त शक्तिसेना समन्विता। भण्डासुर वधोद्युक्त शक्ति सेना समन्विता। She who is accompanied by an army of divine powers prepared to slay Bhandasur, जो भंडासुर के वध के लिए तत्पर दिव्य शक्तियों की सेना से युक्त है। भंडासुर वधोद्युक्त शक्ति सेना समन्विता। भंडासुर वधोद्युक्त शक्ति सेना समन्विता। भंडासुर वधोद्युक्त शक्ति सेना समन्विता। देवर्षिगणसङ्घात स्तूयमानात्मवैभवा। भण्डासुरवधोद्युक्त शक्तिसेना समन्विता। देवर्षिगणसङ्घात स्तूयमानात्मवैभवा। भण्डासुरवधोद्युक्त शक्तिसेना समन्विता। देवर्षिगणसङ्घात स्तूयमानात्मवैभवा। भण्डासुरवधोद्युक्त शक्तिसेना समन्विता। संपत्करी समारूढ सिंधुर व्रज सेविता। संपत्करी समारूढ सिंधुर व्रज सेविता। She who is served by a host of elephants commanded by Sampatkari, जो संपत्करी के अधीन हाथियों के समूह द्वारा सेवित है। संपत्करी समारूढ़ सिंधुर व्रज सेविता। संपत्करी समारूढ़ सिंधुर व्रज सेविता। संपत्करी समारूढ़ सिंधुर व्रज सेविता। अश्वा रूढ़ा धिष्ठि ताश्व कोटि कोटि भिराव्रता। अश्वा रूढ़ा धिष्ठि ताश्व कोटि कोटि भिराव्रता। She who is surrounded by countless million horses commanded by Ashwarudha, जो अश्वारूढ़ा के अधीन असंख्य कोटि अश्वों से घिरी हुई है। अश्वारूढाधिष्ठिताश्वकोटिकोटिभिरावृता। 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 सम्पत्करी समारूढ सिन्धुर व्रजसेविता। अश्वारूढाधिष्ठिताश्व कोटिकोटिभिरावृता। सम्पत्करी समारूढ सिन्धुर व्रजसेविता। अश्वारूढाधिष्ठिताश्व कोटिकोटिभिरावृता। सम्पत्करी समारूढ सिन्धुरव्रजसेविता। अश्वारूढाधिष्ठिताश्व कोटिकोटिभिरावृता। चक्रराज रथारूढ सर्वायुध परिष्कृता। चक्रराज रथारूढ सर्वायुध परिष्कृता। She who is mounted on the royal chariot Chakraraj and equipped with all weapons. जो चक्रराज रथ पर आरूढ़ होकर सभी आयुधों से सुसज्जित है। चक्रराजरथारूढ सर्वायुद्धपरिष्कृता। चक्रराजरथारूढ सर्वायुद्धपरिष्कृता। चक्रराजरथारूढ सर्वायुद्धपरिष्कृता। गेयचक्र रथारूढ मन्त्रिणी परिसेविता। गेयचक्र रथारूढ मन्त्रिणी परिसेविता। She was mounted on the Geya Chakra chariot and is attended by Mantrini, the divine minister Matangi Devi, जो गेय नामक चक्र रथ पर आरूढ़ होकर मंत्रिणी द्वारा सेवित है। गेय चक्र रथारूढ़ मंत्रिणी परिसेविता। गेय चक्र रथारूढ़ मंत्रिणी परिसेविता। गेय चक्र रथारूढ़ मंत्रिणी परिसेविता। चक्रराजरथारूढ़ सर्वायुद्धपरिष्कृता। गेयचक्ररथारूढ़ मंत्रिणी परिसेविता। चक्रराजरथारूढ़ सर्वायुद्धपरिष्कृता। गेयचक्ररथारूढ़ मंत्रिणी परिसेविता। चक्रराजरथारूढ़ सर्वायुद्धपरिष्कृता। गेयचक्ररथारूढ़ मंत्रिणी परिसेविता। किरिचक्र रथारूढ़ दण्डनाथा पुरस्कृता। किरिचक्र रथारूढ़ दण्डनाथा पुरस्कृता। She who is mounted on the Kirichakra chariot and is preceded by Dandanatha, the commander of the forces. जो किरिचक्र रथ पर आरूढ़ होकर दंडनाथा द्वारा अग्रसर की जाती है। किरिचक्र रथारूढ़ दंडनाथा पुरस्कृता। किरिचक्र रथारूढ़ दंडनाथा पुरस्कृता। किरिचक्र रथारूढ़ दंडनाथा पुरस्कृता। ज्वालामालिनी काक्षिप्त वह्नि प्राकारमध्यगा। ज्वाला मालिनी काक्षिप्त वह्नि प्राकारमध्यगा। Madhyaga, she who is situated at the center of the fortress of fire created by Jwalamalini, the goddess of fire, जो ज्वाला मालिनी अग्नि की देवी द्वारा निर्मित अग्नि प्राकार के मध्य स्थित है। ज्वालामालिनिका क्षिप्त वह्नि प्राकारमध्यगा। ज्वालामालिनिका क्षिप्त वह्नि प्राकारमध्यगा। ज्वालामालिनिका क्षिप्त वह्नि प्राकारमध्यगा। गिरिचक्ररथारूढ दण्डनाथ पुरस्कृता। ज्वालामालिनिका क्षिप्त वह्नि प्राकारमध्यगा। गिरिचक्ररथारूढ दण्डनाथ पुरस्कृता। ज्वालामालिनिका क्षिप्त वह्नि प्राकारमध्यगा। गिरिचक्ररथारूढ दण्डनाथ पुरस्कृता। ज्वालामालिनिका क्षिप्त वह्नि प्राकारमध्यगा। भण्डसैन्य वधोद्युक्त शक्तिविक्रमहर्षिता। भण्डसैन्य वधोद्युक्त शक्तिविक्रमहर्षिता। She who rejoices in the valor of the divine powers engaged in destroying the armor of Bhanda, जो भंडासुर की सेना के वध में संलग्न दिव्य शक्तियों के पराक्रम से प्रसन्न होती है। भण्डसैन्यवधोद्युक्त शक्तिविक्रमहर्षिता। भण्डसैन्यवधोद्युक्त शक्तिविक्रमहर्षिता। भण्डसैन्यवधोद्युक्त शक्तिविक्रमहर्षिता। नित्या पराक्रमाटोप निरीक्षण समुत्सुका। नित्या पराक्रमाटोप निरीक्षण समुत्सुका। She who is ever eager to behold the valor and majesty of her forces, जो अपनी शक्तियों के पराक्रम और ऐश्वर्य को देखने के लिए सदा उत्सुक रहती है। नित्या पराक्रमाटोप निरीक्षण समुत्सुका। नित्या पराक्रमाटोप निरीक्षण समुत्सुका। नित्या पराक्रमाटोप निरीक्षण समुत्सुका। भण्डसैन्यवधोद्युक्त शक्तिविक्रमहर्षिता। नित्या पराक्रमाटोप निरीक्षण समुत्सुका। भण्डसैन्यवधोद्युक्त शक्तिविक्रमहर्षिता। नित्या पराक्रमाटोप निरीक्षण समुत्सुका। भण्डसैन्यवधोद्युक्त शक्तिविक्रमहर्षिता। नित्या पराक्रमाटोप निरीक्षण समुत्सुका। This brings us to the end of day 14 learning. If you are evolving through this journey, kindly like, share and subscribe. Let us now recite all the names and verses we have learned so far. Shri Mata Shri Maharagni Shrimad Simhasaneshwari Chidagnikunda Sambhuta Devakarya Samudyata Udyadbhanu Sahasrabha Chaturbhahu Samanvita Ragaswarupa Pashadhya क्रोधाकाराङ्कुशोज्ज्वला। मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका। निजारूणप्रभापूरमच्चद्ब्रह्माण्डमण्डला। चम्पकाशोकपुन्नाग सौगन्धिकलसत्कचा। कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता। अष्टमी चन्द्रविभ्राज दलिकस्थलशोभिता। मुखचन्द्रकलङ्काभ मृगनाभिविशेषका। वदनस्मरमाङ्गल्य गृहतोरणचिल्लिका। वक्त्रलक्ष्मीपरिवाह चलन्मीनाभलोचना। नवचम्पकपुष्पाभ नासादण्डविराजिता। ताराकान्तितिरस्कारी नासाभरणभासुरा। कदम्बमञ्जरीक्लृप्त कर्णपूरमनोहरा। ताटङ्कयुगलीभूत तपनोडुपमण्डला। पद्मरागशिलादर्श परिभावी कपोलभूः। नवविद्रुमबिम्बश्री न्यक्कारी रदनच्छदा। शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्ज्वला। कर्पूरवीटिकामोद समाकर्षिदिगन्तरा। निजसल्लापमाधुर्य विनिर्भर्त्सितकच्छपी। मन्दस्मितप्रभापूरमज्जत्कामेश मानसा। अनाकलितसादृश्य चिबुकश्रीविराजिता। कामेशबद्धमाङ्गल्य सूत्रशोभितकन्धरा। कनकाङ्गदकेयूर कमनीयभुजान्विता। रत्नग्रैवेयचिन्ताक लोलमुक्ताफलान्विता। कामेश्वरप्रेमरत्न मणिप्रतिपणस्तनी। नाभ्यालवालरोमाली लताफलकुचद्वयी। लक्ष्यरोमलताधारता समुन्नेयमध्यमा। स्तनभारदलन्मध्य पट्टबन्धवलित्रया। अरुणारुणकौसुम्भ वस्त्रभास्वतकटीतटी। रत्नकिङ्किणिकारम्य रशनादामभूषिता। कामेशज्ञातसौभाग्य माधवोरुद्वयान्विता। माणिक्यमुकुटाकार जानुद्वयविराजिता। इन्द्रगोपपरिक्षिप्त स्मरतूणाभजङ्घिका। गूढगुल्फा कूर्मपृष्ठजयिष्णुप्रपदान्विता। नखदीधितिसञ्छन्न नमज्जनतमो गुणा। पदद्वयप्रभाजाल पराकृतसरोरुहा। शिञ्जानमणिमञ्जीर मण्डितश्रीपदाम्बुजा। मरालीमन्दगमना महालावण्यशेवधीः। सर्वारुणानविद्याङ्गी सर्वाभरणभूषिता। शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा। सुमेरुमध्यशृङ्गस्था श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवीसंस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्घात स्तूयमानात्मवैभवा भण्डासुरवधोद्युक्त शक्तिसेना समन्विता सम्पत्करी समारूढ सिन्धुरव्रजसेविता अश्वारूढाधिष्ठिताश्व कोटिकोटिभिरावृता चक्रराजरथारूढ सर्वायुद्धपरिष्कृता गेयचक्ररथारूढ मन्त्रिणी परिसेविता किरीचक्ररथारूढ दण्डनाथ पुरस्कृता ज्वालामालिनिकाक्षिप्त वह्निप्राकारमध्यगा भण्डसैन्यवधोद्युक्त शक्तिविक्रमहर्षिता नित्या पराक्रमाटोप निरीक्षणसमुत्सुका With this, we come to the end of our day 14 in the journey. Thank you for being a part of this journey. May we offer the knowledge gained and the ignorance that still remains at the feet of the Divine Mother. If you are evolving through this journey, kindly like, share, and subscribe. Please feel free to leave your questions in the comments. I will meet you in the next video. Shri Matre Namaha. Om Namah Shivaya.